वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेभ्यः हार्दं स्वागतं व्याहरामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरे स्त्रीप्रत्यय प्रकरणम् अव्ययीभाव प्रकरणं च समाश्रित्य यत् दशमं पत्रं प्रवर्तते तत्र अव्ययीभाव समास प्रकरणे गोस्त्रियोरुपसर्जनस्य इत्यादि सूत्रत्रय विचारः क्रियते। अस्य पाठस्य मुख्याः अंशाः सन्ति आदौ प्रस्तावना, ततः उपोद्घातः, तदनु गोस्त्रियोरुपसर्जनस्य इति सूत्रार्थविचारः, ततः नाव्ययीभावादतोमुत्वपञ्चम्याः इति सूत्रार्थविचारः, अन्ते तृतीया सप्तम्योर्बहुलम् इति सूत्रार्थविचारः इत्येते अंशाः अस्मिन् पाठे प्रामुख्यं वहन्ति। अतीते पाठे उपसर्जनं पूर्वम् इति सूत्रार्थः विचारितः। राज्ञः कुमार्याः इत्यत्र परिनिष्ठितविभक्त्या समासे कुमारी शब्दस्य पूर्वनिपातः प्राप्नोति इति शङ्का, तद्वारणं च कृतम्। ततः पश्चात् एकविभक्ति च पूर्वनिपाते इति सूत्रार्थः विचारितः। तदवसरे परिनिष्ठितविभक्त्या समासः, प्रथमाविभक्त्यन्तेन च समासः इत्यंशद्वयेपि भाष्यप्रामाण्यं प्रदर्शितम्। समासापेक्षया नीतविभक्तिकस्यैव उपसर्जनत्वं न तु विग्रहापेक्षया इत्यंशः महता विस्तरेण विचारितः। अन्यथा सभार्यः इत्यत्र नाम समासापेक्षया नियतविभक्तिकस्य उपसर्जनत्वम् इति नियमः यदि नाङ्गीक्रियते चेत् सभार्यः इत्यत्र ह्रस्वनापत्तिः इत्येवमाद्याः अंशाः अतीते पाठे विचारिताः। अस्मिन् पाठे गोस्त्रियोरुपसर्जनस्य इति सूत्रार्थविचारः आदौ क्रियते। तत्र स्त्रीशब्दे स्वरितत्वेन गोस्त्रियोरुपसर्जनस्य इति सूत्रे स्त्रीशब्दे चातुर्थिकप्रत्ययस्यैव ह्रस्वः इति। चातुर्थिकप्रत्ययो नाम चतुर्थे अध्याये नाम स्त्रियाम् इत्यधिकारे यः स्त्रीप्रत्ययः तस्यैव अत्र ह्रस्वः इति निरूप्यते। शास्त्रीयोपसर्जनस्यैव ग्रहणम् इति च प्रतिपाद्यते। तदनु नाव्ययीभावादौतौतपञ्चम्याः इति सूत्रार्थविचारावसरे अपदिशम् इत्यत्र नपुंसकह्रस्वत्वस्याप्यङ्गीकारः नाम अपदिशम् इत्यत्र गोस्त्रियोरुपसर्जनस्य इति सूत्रेण ह्रस्वः कर्तुं शक्यते। एवं ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रेणापि ह्रस्वः कर्तुं शक्यते इत्यंशः प्रतिपादितः। तत्र लिङ्गविशिष्टपरिभाषायाः अनित्यत्वेन अपदिशम् इत्यत्र टच् प्रत्ययः समासान्तः न प्रवर्तते इति च निरूप्यते। अन्ते तृतीया सप्तम्योर्बहुलम् इति सूत्रे बहुलग्रहणप्रयोजनं च विचारयिष्यते। आदौ गोस्त्रियोरुपसर्जनस्य इति सूत्रस्य लघुव्याख्यानम्। अष्टाध्याय्यां प्रथमे अध्याये द्वितीये पादे 48तममिदं सूत्रं गोस्त्रियोरुपसर्जनस्य इति। गौश्च स्त्री च गोस्त्रियौ तयोः गोस्त्रियोः इत्येवं द्वन्द्वसमासः। ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रात् ह्रस्वः इति पदं नपुंसके इति च पदम् अनुवर्तते। अत्र सूत्रे उपसर्जनस्य इति पदं गोस्त्रियोर्विशेषणं नाम गोरपि विशेषणं भवति, एवं स्त्रियाः अपि विशेषणं भवति। एकवचनं प्रत्येकाभिप्रायेण नाम उपसर्जनस्य गोशब्दस्य
उपसर्जनस्य स्त्री प्रत्ययान्तस्य इत्येवं रीत्या अन्यथा गोस्त्रियोरुपसर्जनयोः नाम उपसर्जनयोः गोस्त्रियोः इति वक्तव्यं स्यात्। एकवचनं किमर्थमित्युक्ते प्रत्येकाभिप्रायेण। अनन्तरं तदन्तविधिः उपसर्जनपदेन एकविभक्तिचापोरिणिपाते इति विहित उपसर्जसंज्ञायाः अत्र ग्रहणं भवति। तथा च उपसर्जनं यो गोशब्दः स्त्री प्रत्ययान्तञ्च तदन्तस्य प्रातिपदिकस्य ह्रस्वः स्यात् इति सूत्रार्थः भवति। उदाहरणं चित्रगुः। चित्राः गावः यस्य सः इत्यस्मिन्नर्थे अनेकमन्यपदार्थे इति सूत्रेण बहुव्रीहि समासे प्रातिपदिकसंज्ञायां सुपो धातुप्रातिपदिकसूत्रेण सुपः लुकि चित्रगो इत्यत्र अत्र प्रकृतसूत्रेण गोशब्दस्य ह्रस्वः भवति ओकारस्य उकारः चित्रगु सुप्रत्ययुक्तसर्गे च चित्रगुः। एवं निष्कौशाम्बिः कौशाम्ब्याः निष्क्रान्तः इत्यस्मिन्नर्थे कौशाम्बी ङसि निर् इति स्थिते निरादयः क्रान्ताद्यर्थे पञ्चम्या इति वार्तकेन प्रादिसमासः क्रियते। ततः एकविभक्तिचापोरिणिपाते इति सूत्रेण कौशाम्बी इति शब्दस्य उपसर्जनसंज्ञा तस्य पोरिणिपातस्तु न उपसर्जनं पूर्वसूत्रेण पोरिणिपातस्तु नास्ति। तथा च निष्कौशाम्बी इति स्थिते प्रकृतसूत्रेण नाम स्त्रीप्रत्ययान्तस्य उपसर्जनस्य ह्रस्वः इति ईकारस्य ह्रस्वे कृते निष्कौशाम्बिः इत्येवं रीत्या अस्य सूत्रस्य चित्रगुः निष्कौशाम्बिः इत्येवमादीनि उदाहरणानि भवन्ति। अत्र शेखरकाराः अत्र स्त्रीशब्दः स्वरीयते तेन स्त्र्यधिकारोक्तचातुर्थिकप्रत्ययलाभः उपसर्जनस्य इति गोस्त्रियोर्विशेषणम् प्रत्ययग्रहणपरिभाषया च स्त्रीशब्देन तदन्तग्रहणम् ताभ्याञ्च प्रातिपदिकविशेषणात् तदन्तविधिरित्याह उपसर्जनञ्च इत्यादि। गोकुलं राजकुमारीपुत्रः इत्यादौ तु न दोषः महासंज्ञाकरणेन येन शब्देन समासविधौ यत् प्रथमानिर्दिष्टं तस्य तं प्रत्येव उक्तरीत्या अप्रधानत्वेन उपसर्जनत्वात् प्रत्यासत्या तदन्त तत्समास प्रातिपदिकान्त्यस्यैव ह्रस्वः इत्यदोषः इति भाष्ये स्पष्टम्। तत्र हि एवं भाष्यम् अप्रधानमुपसर्जनम् इति सम्बन्धिशब्दावेतौ तत्र सम्बन्धात् एतद् गन्तव्यं यं प्रति यदप्रधानं तस्य चेत् सः अन्तः भवति इति। यत् नाम प्रथमानिर्दिष्टं तस्य तद्घटितसमुदायस्य सः अप्रधानशब्दः अन्तः भवति इति भाष्यार्थः। सम्प्रति नागेशोपाध्यायस्य आशयः कः इति विचारयामः। अस्मिन् सूत्रे स्त्रीशब्दः स्वरयिष्यते इति नाम स्वरितस्वरः अत्र क्रियते तेन स्वरितेनाधिकारः इति अर्थलाभात् स्त्रियाम् इत्यधिकारोक्तस्त्रीप्रत्ययानामेव ग्रहणं स्त्रीशब्देन तेन एवं रीत्या कथनेन अतिलक्ष्मीः अतिश्रीः इत्यादिषु स्थलेषु दीर्घस्य ईकारस्य ह्रस्वः न भवति। कुतः? अतिलक्ष्मी इत्यत्र यद्यपि ईकारः श्रूयते अनन्तरम् अतिलक्ष्मी इति शब्दः स्त्रीबोधकश्च किन्तु अत्र कथम् ईकारः आगतः इत्युक्ते लक्षेर्मुट् च इति उणादिसूत्रेण लक्षधातोः ई प्रत्ययः तस्य ई प्रत्ययस्य मुट् आगमस्य कृतः लक्षो मु ई मी लक्ष्मी एतावता यद्यपि अत्र दीर्घः ईकारः श्रूयते अतिलक्ष्मी इति शब्दः स्त्रीवाचकश्च किन्तु अत्र श्रूयमाणः ईकारः न स्त्रियामित्यधिकारोक्तः यथा ङीप् ङीष् ङीन् इति त्रयः स्त्रियामित्यधिकारोक्तः तद्वदत्र ईकारः नङीप् नङीष् नङीन्। एवमेव अतिश्रीः इत्यत्र
श्री धातुः नाम श्रियम् अतिक्रान्त अत्र श्रीसेवायामिति धातोः क्विब् वचि प्रच्छायतस्तु कटपृजुश्रीणां दीर्घो असंप्रसारणञ्च इति वार्तिकेन क्विप् प्रत्ययः एवं दीर्घ ईकारस्य तत्र विधीयते। तथा च किं जातं श्री क्विप् क्विप् सर्वलोपि। यद्यपि अत्र अतिश्रीः इति शब्दः स्त्रीवाचकः भवेन्नाम, किन्तु अत्र श्रूयमाणः ईकारः न स्त्रियामित्यधिकारोक्तः, किन्तु क्विब्वचि इत्यादिना वार्तिकेन समागतः इति हेतोः अत्र ईकारस्य ह्रस्वः नास्ति इति अयम् अंशः शब्दकौस्तुभे दीक्षितमहाशयैः सुस्पष्टतया प्रतिपादितः। अनन्तरम् उपसर्जनम् इति पदम् अस्मिन् सूत्रे गोः स्त्रियाश्च विशेषणम्। स्त्रीशब्देन स्त्रीप्रत्ययग्रहणात् प्रत्ययग्रहणपरिभाषया तदन्तविधिः, अतएव स्त्रीप्रत्ययान्तस्य इति। इदमुभयं प्रातिपदिकविशेषणं पुनः तदन्तविधिः। तथा च उपसर्जनं योगो शब्दः स्त्रीप्रत्ययान्तञ्च तदन्तस्य प्रातिपदिकस्य ह्रस्वः इति निष्कृष्टः अर्थः। अत्र प्रश्नः, भोः गोशब्दस्य ह्रस्वः अनेन विधीयते यथा चित्रगुः। तर्हि गोकुलं, गोक्षीरं, गोपालकः अत्रापि ह्रस्वः प्राप्नोति इति। कथम् इत्युक्ते स पृच्छति, अत्र गोशब्दस्य त्रिष्वपि स्थलेषु उपसर्जनसंज्ञा वर्तते। गोकुलं, गोक्षीरं, गोपालकः। कथम्? अत्र गोः कुलं गोकुलम् अथवा गवां कुलं गोकुलं, गवां क्षीरं गोक्षीरं, गवां पालकः गोपालकः इति त्रिष्वपि षष्ठी इति सूत्रेण षष्ठी तत्पुरुषसमासः विहितः। तत्र षष्ठी इति सूत्रे प्रथमाविभक्त्यन्तं पदं भवति षष्ठी इति पदं। तथा च प्रथमानिर्दिष्टं समासोपसर्जनम् इति सूत्रेण उपसर्जनसंज्ञा त्रिष्वपि स्थलेषु गोशब्दस्य अस्ति इति हेतोः प्रकृतसूत्रेण ओकारस्य ह्रस्वः स्यात्। एवं राजकुमारी पुत्रः इत्यत्र ईकारस्य च प्राप्नोति। कथं तत्र? राज्ञः कुमारी राजकुमारी, राजकुमार्याः पुत्रः नाम राजकुमारी ङस् पुत्रसु, अत्रापि षष्ठी इति सूत्रेण षष्ठी तत्पुरुषसमासः। अनन्तरं प्रथमानिर्दिष्टं समासोपसर्जनसूत्रानुसारेण राजकुमारी इति शब्दस्य उपसर्जनसंज्ञा वर्तते। स्त्रीप्रत्ययान्तोऽयं शब्दः, अतः अत्रापि ह्रस्वः प्राप्नोति। एतावत् किं जातं? गोकुलं, गोक्षीरं, गोपालकः इत्यत्र गोशब्दः श्रूयते इति हेतोः ह्रस्वः प्राप्नोति। राजकुमारी पुत्रः इत्यत्र स्त्रीप्रत्ययान्तोऽयं शब्दः दीर्घान्तः वर्तते हेतोः अत्रापि ईकारस्य ह्रस्वः प्राप्नोति। अत्र कथं ह्रस्वः वार्यते इति शङ्का। समाधानम् उच्यते, भोः उपसर्जनस्य ससम्बन्धिकतया यस्य प्रातिपदिकस्य ह्रस्वः तदर्थं प्रति यद्युत्तरपदभूतयोः गोस्त्रियोः गुणीभूतता तदा ह्रस्वः। प्रकृते गोः जावृतश्रिता कुलं प्रति गुणीभावेपि नाम कुलापेक्षया गोः गुणीभावः, किन्तु गां प्रति अदधात्वात् गोदृष्ट्या अत्र अपराधान्यं उपसर्जनत्वं नास्ति इति ह्रस्वः न प्रवर्तते। एवं द्वितीयः दोषः कुत्र दर्शितः? राजकुमारी पुत्रः। कुमार्याश्च पुत्रं प्रति गुणभावेपि राजानं प्रत्यदधात्वात्, राजानं प्रति अदधात्वात् नाम गुणभावाभावात् उपसर्जनसंज्ञायाः अभावेन ह्रस्वः न प्रवर्तते। इत्येवं रीत्या गोकुलं, गोक्षीरं, गोपालकः इत्यत्र गोशब्दनिमित्तकः यः ह्रस्वः प्राप्तः सः वारितः। एवं राजकुमारी पुत्रः इत्यत्र स्त्रीप्रत्ययान्तः दीर्घान्तः यः वर्तते अत्र प्राप्तः ह्रस्वश्च वारितः। अत्र भाष्यप्रामाण्यं कथम् इत्युक्ते पूर्वपदस्य च प्रतिषेधो वक्तव्यः। नाम
गोकुलं गोक्षीरम् एवं राजकुमारी पुत्रः इत्यादिषु स्थलेषु गोस्त्रियोर्विसर्जनस्य ह्रस्वः कुतो न भवति इत्यत्र भाष्यमपि प्रमाणतया दर्शितम् अत्र कथम् इत्युक्ते पूर्वपदस्य च प्रतिषेधो वक्तव्यः गो समासनिवृत्त्यर्थं गोनिवृत्त्यर्थ इति शङ्का नाम पूर्वपदस्य च प्रतिषेधो वक्तव्यः गोकुलं गोक्षीरम् इत्यत्र एवं राजकुमारी पुत्रः इत्यत्र च गो समासनिवृत्त्यर्थं गो शब्दः यत्र श्रूयते एवं तत्र राजकुमारी पुत्र इत्यादौ च तत्र उच्यते भोः प्रतिषेधः नावश्यकः आदौ गोनिवृत्त्यर्थेन तावन्नार्थः गोकुलं गोक्षीरमित्यत्र ह्रस्वस्य वारणार्थं तु वचनम् अनावश्यकं कुतः गोन्दस्य प्रातिपदिकस्य उपसर्जनस्य ह्रस्वः भवति इत्युच्यते यथा चित्रगो गोन्दं प्रातिपदिकं गोकुलं गोक्षीरं गोपालकः इत्यत्र किं जातं गोशब्दः श्रूयते किन्तु गोन्दं प्रातिपदिकमिदं नास्ति गोशब्दः आदौ वर्तते गोन्दं प्रातिपदिकं नास्ति इति हेतोः अत्र ह्रस्वः न प्रवर्तते द्वितीयं राजकुमारी पुत्रः तत्र भाष्ये उक्तं समासनिवृत्त्यर्थेनापि नार्थः स्त्रियन्तस्य प्रातिपदिकस्य उपसर्जनः स्वः भवति इत्युच्यते अप्रधानम् उपसर्जनम् इति च सम्बन्धि शब्दौ एतौ अप्रधानम् इति पदम् उपसर्जनम् इति च पदं सम्बन्धि शब्दवाचकत्वेन स्वीक्रियते तत्र सम्बन्धात् गन्तव्यं यं प्रति यदप्रधानं तस्य चेत् सः अन्तः भवति इति तद्रीत्या इतः पूर्वमुक्तया रीत्या निष्कौशाम्बिः इत्यत्र भवति प्रकृते किं जातम् अन्ते नास्ति इति हेतोः न दोषः अनया रीत्या पूर्वपदस्य च प्रतिषेधो वक्तव्यः गोसमासनिवृत्त्यर्थम् इति वार्तिकमारब्धं यत् तत् निराकृतं तत्र वार्तिके प्रसङ्गादुच्यते गोसमासनिवृत्त्यर्थम् इति पदं वर्तते गौश्च समासश्च गोसमासौ गोसमासौ निवृत्तिः अर्थः प्रयोजनं यस्मिन् तत् गोसमासनिवृत्त्यर्थं द्वन्द्वगर्भित बहुपद बहुव्रीहि समासः अनन्तरम् अत्र शास्त्रीयोपसर्जनत्वमेव ग्राह्यम् इति अयं कश्चन नूतनः अंशः अस्मिन् सूत्रे उपसर्जनपदेन लौकिकम् उपसर्जनम् इति न शास्त्रीयोपसर्जनमेव स्वीक्रियते कथम् इत्युक्ते यद्यपि कुक्कुटमयूर्यौ इति द्वन्द्वे नाम कुक्कुटश्च मयूरी च कुक्कुटमयूर्यौ इति द्वन्द्वे बहुव्रीहौ इव एकविभक्तिचापूर्णिपाते इत्युपसर्जनत्वं वर्तते मयूरी इत्यस्य तत्र द्वन्द्वः प्रथमान्तानामेव इति चार्थे द्वन्द्वः इत्यत्र वक्ष्यते एकविभक्तीत्युपसर्जनसंज्ञा प्रधानार्थकस्यैव इति मतेऽपि उद्भूतावयव साहित्यं प्रति मयूरीपदार्थस्य तत्त्वमस्ति सर्वत्र द्वन्द्वे साहित्यमेव विशेष्यम् इति चार्थसूत्रे भाष्ये स्पष्टं तथापि एतावत् अत्र ह्रस्वः प्राप्नोति इति भाष्ये द्वन्द्वेन इति वचनारम्भात् न दोषः अत एव कुमारीम् इच्छन् ब्राह्मणः कुमारी इत्यत्र ह्रस्वः न प्रथमानिर्दिष्टम् इत्यादेः शास्त्रीयस्यैव उपसर्जनस्य ग्रहणात् अत एव गोबष्कयिणी इत्यादौ बष्कयिणी शब्दस्य गुणशब्दत्वात् अप्रधानत्वेपि तदन्तस्य ह्रस्वो न एतच्च इद्गोण्याहित सूत्रे भाष्ये स्पष्टम् इति नागेशोपाध्यायस्य आशयः इदानीं पङ्क्तयः आशयः विवरिष्यते कुक्कुटमयूर्यौ कुक्कुटश्च मयूरी च कुक्कुटमयूर्यौ इति चार्थे द्वन्द्वहित सूत्रेण द्वन्द्वसमासः अत्र चित्राः गावः यस्य सः चित्रगुः इत्यत्र इव एकविभक्तिचापूर्णिपाते इति सूत्रेण उपसर्जनत्वं तेन प्रकृतसूत्रेण नाम चित्र यतोहि एकविभक्तिचापूर्णिपाते चित्राः गावः यस्य सः इति
एवं कुक्कुटस्य मयूरे च तेन प्रकृतसूत्रेण मयूरी शब्दे नाम गोस्त्रीयसूत्रे मयूरी शब्दे ह्रस्वः कुतो न इति शङ्का समाधानोक्तं द्वन्द्वे प्रतिषेधः स्पष्टं वर्तते समाधानं द्वन्द्वविषये तु गोस्त्रीयोर्विसर्जनसूत्रस्य प्रवृत्तिः नास्ति इति अत्र कैयटः समासार्थे अवयवार्थस्य अप्राधान्यात् प्रथमा निर्दिष्टत्वाच्च मयूरी शब्दस्य उपसर्जनत्वम् अवयवार्थस्य धव खदिरादिरूप अवयवार्थस्य शेखरपङ्क्तिषु अप्राधान्यात् उद्भूतावयव भेद समूहः समासार्थः तत्र अवयवाप्राधान्यम् एवञ्च अप्रधानत्वम् उपसर्जनत्वम् इति मयूरी शब्दस्य उपसर्जनत्वम् इति भावः प्रथमानिर्दिष्टम् उपसर्जनम् इति सूत्रे शास्त्रीयोपसर्जनमेव स्वीक्रियते अत एव कुमारीम् इच्छन् ब्राह्मणः कुमारी इत्यत्र यद्यपि कुमारी शब्दः वर्तते एवं स्त्री प्रत्ययान्त एवं शब्दः किन्तु अत्र किं जातं कुमारीम् इच्छन् कश्चन ब्राह्मणः इति हेतोः पुंसि अयं शब्दः इति हेतोः नात्र ह्रस्वः प्रवर्तते एवं गोबष्कयणी इत्यत्रापि ह्रस्वः न अयम् अंशः इद्गोण्याः इति सूत्रे भाष्ये स्पष्टः इति शेखरकारैः उक्तम् तत् सूत्रार्थः कः इत्युक्ते गोण्याः इत् तद्धितलुकी नाम गोडी शब्दे श्रूयमाणस्य दीर्घस्य ईकारस्य इत् नाम ह्रस्व ईकारः भवति तद्धितलुकी यथा पञ्चभिः गोणीभिः क्रीतः पञ्चगोणिः अत्र पश्यन्तु पञ्चभिः गोणीभिः क्रीत इत्यस्मिन् अर्थे पञ्चगोणी इत्यस्मात् तेन क्रीतं ठै ततः द्विगोर्लुगनपत्ये इति सूत्रेण ठयः लुक् लुक् तद्धितलुकी इति सूत्रेण जाग्रते श्रूयतां पञ्चगोणी इत्यत्र यः ईकारः स्त्रीप्रत्ययः वर्तते तस्य लुक् प्राप्तः लुक् तद्धितलुकी इति प्राप्ते अनेन सूत्रेण ईकारस्य स्थाने ह्रस्वः विहितः तेन पञ्चगोणी सुप्रत्ययत्वसर्गे च पञ्चगोणिः एवम् अत्र प्रक्रिया अत्र भाष्यम् इद्गोण्याः इति न वक्तव्यम् इदं सूत्रं मास्तु कुतः इत्युक्ते गोण्या न इत्येव सिद्धं नार्थः इत्वेन एवमपि इद्गोण्याः इति न वक्तव्यं गोण्या न इत्येव सिद्धं नार्थः इत्वेन कः आशयः इति चेत् इदानीं पञ्चगोणिः द्रुपमिष्टं तत्र दीर्घस्य ईकारस्य स्थाने गोस्त्रीयोर्वसनसूत्रेण ह्रस्वीकृते सति पञ्चगोणी इति सिद्धमेव तर्हि इद्विधानं प्रकृतसूत्रेण व्यर्थम् इति शङ्का समाधानम् उच्यते मात्रार्थमिदं वक्तव्यम् इदं सूत्रम् इद्गोण्य इति सूत्रं मात्रार्थं वक्तव्यं न मात्रार्थे यथा गोणी मात्रम् इदं गोणिः अत्र गोणी शब्दात् प्रमाणे द्वयस्य च दग्धने मात्रचः इति सूत्रेण प्रमाणे अर्थे मात्रच प्रत्ययः उच्यते तस्य च मात्रच प्रत्ययस्य लुक् अत्र किं जातम् इदानीं गोणी मात्रं गोणिः अत्र भवदुक्तरीत्या गोस्त्रीयोर्विसर्जनस्य सूत्रेण ह्रस्वः वक्तुं न शक्यते कुतः इत्युक्ते उपसर्जनं योगो शब्दः स्त्री प्रत्ययान्तं च तादृशमत्र उपसर्जनसंज्ञा अत्र नास्ति अतः तत्सिद्ध्यर्थं इद्गोणी सूत्रम् आवश्यकं गोणी शब्दस्य गोणी परिच्छेद्ये वृत्तौ अपि न शास्त्रीयम् उपसर्जनत्वमिति भावः अनन्तरम् अतिराजकुमारिः इत्यत्र कुमारी शब्दस्य अनुपसर्जनत्वम् अतिराजकुमारिरित्यादौ स्त्रीप्रत्यये तदादनीयम निषेधात् राजकुमारी इत्यस्य स्त्रीप्रत्ययान्तत्वं न च तस्य अत्यर्थं प्रति उपसर्जनत्वेन कथं स्त्रीप्रत्ययान्तत्वम् उपसर्जन स्त्रीप्रत्यये तदादनीयमादिति वाच्यं यस्य समुदायस्य स्त्रीप्रत्ययान्तत्वमानेयं तदर्थं प्रति स्त्रीप्रत्ययस्य अनुपसर्जनत्वमेव इत्यदोषात् प्रत्यासत्य
तादृश अनुपसर्जनत्वस्यैव निषेधनिमित्तत्वात् अस्य च अतिक्रान्तार्थं प्रत्युपसर्जनत्वेऽपि राजकुमारी इत्येतदर्थं प्रत्यनुपसर्जनत्वमेव इति दिक्। कः आशयः शेखरकाराणाम् इति चेत् राज्ञः कुमारी राजकुमारी षष्ठी तत्पुरुषः ताम् अतिक्रान्तः इत्यस्मिन्नर्थे राजकुमारी अम् इति स्थिते पूर्वमुक्तया रीत्या अत्यादेः क्रान्त्याद्यर्थे द्वितीयया इति वार्तिकेन प्रादिसमासः भवति। अनन्तरम् उपसर्जनसंज्ञा भवति अतिराजकुमारी इति स्थिते गोस्त्रीयोर्वसुस्त्रेण ह्रस्वः क्रियते अतिराजकुमारी सुप्रत्ययर्तिसर्गे च अतिराजकुमारिः। स्त्रीप्रत्यये तदादनीयम अभावात् स्त्रीप्रत्ययचारुपसर्जनेन गोस्त्रियोरिति सूत्रेण ह्रस्वः प्रवर्तते इति अस्माकं सिद्धान्तः। अत्र प्रश्नः राजकुमारी शब्दार्थस्य अत्यर्थं प्रति उपसर्जनत्वेन कथं स्त्री प्रत्ययान्तत्वं, नाम अत्र स्त्रियाः प्राधान्यं नास्ति। अतः राजकुमारी शब्दार्थस्य अत्यर्थं प्रति उपसर्जनत्वेन कथं स्त्री प्रत्ययान्तत्वं, स्त्री प्रत्ययान्तत्वम् अस्ति चेत् ह्रस्वः वक्तुं शक्यते, किन्तु अत्र स्त्री प्रत्ययान्तत्वं नास्ति इति प्रश्नः। समाधानं यस्य समुदायस्य नाम राजकुमारी इत्यत्र स्त्री प्रत्ययान्तत्वमानेयं तदर्थं प्रति स्त्री प्रत्ययस्य अनुपसर्जनत्वम् इत्यङ्गीकारेण न दोषः। तथा च प्रत्यासत्य तादृशानुपसर्जनस्यैव निषेधनिमित्तता इतः पूर्वमुक्तम् अधिराजकुमारीपुत्रः इत्यादिषु स्थलेषु अस्य नाम राजकुमारी इति समुदायस्य अतिक्रान्तार्थं प्रत्युपसर्जनत्वेपि राजकुमारी इत्येनं प्रति नाम स्वीयमर्थं प्रति अनुपसर्जनत्वमेव। अतः स्त्री प्रत्यये तदादनीयः नास्ति, तदभावे च अत्र ह्रस्वः वक्तुं शक्यः। एतावता गोस्त्रियोरुपसर्जनस्य इति सूत्रार्थविचारः सम्पन्नः। ततः द्वितीयं सूत्रं नाव्ययीभावादतोऽन्तो पञ्चम्याः। आदौ एतत् सूत्रस्य लघुव्याख्यानम्। अष्टाध्याय्यां द्वितीयाध्यायस्य चतुर्थे पादे 83तमम् इदं सूत्रं नाव्ययीभावादतोऽन्तो पञ्चम्याः इति। न अव्ययीभावात् अतः अम् तु अपञ्चम्याः इत्यावृत्य षट्पदमिदं सूत्रम्। अत्र ण्यक्षत्रियारसंज्ञितो यूनि लुगणियोः इति सूत्रेण लुक् इति पदम् अनुवर्तते। अव्ययादाप्सुपः इत्यस्मात् सूत्रात् सुपः इति पदम् अनुवर्तते। सूत्रे अस्मिन् नाम अतः इति पदं वर्तते, तेन वर्णग्रहणे तदन्तग्रहणं। तथा च एवं सूत्रार्थः अदन्तादव्ययीभावात् सुपो न लुक् तस्य सुपः इत्यर्थः। पंचमीं विना अमादेशः यथा अपदिशं दिशयोर्मध्ये अथवा दिशोः मध्ये इत्यस्मिन्नर्थे दिशा ओसु अप इति स्थिते अव्ययं समर्थेन सह समस्यते इत्यनेन तत्र समास अव्ययीभावसमासः भवति, प्रातिपदिकसंज्ञा भवति, सुब्लुक् भवति। प्रथमानिर्दिष्टं समासोपसर्जनमिति सूत्रेण अप इत्यस्य उपसर्जनत्वं, तेन उपसर्जनं पूर्वनिपाते सति अपदिशा। अनन्तरम् एकविभक्तिचापूर्वनिपाते सूत्रेण दिशा शब्दस्य उपसर्जनत्वं, तेन गोस्त्रीयोर्वसर्जनसूत्रेण ह्रस्वीकृते अपदिश। ततः सुप्रत्यये अव्ययादाप्सुपः इति सूत्रेण लुकि प्राप्ते अनेन तन्निषेधे सुस्थाने अम् आदेशे च अपदिशम् इति सिद्ध्यति। तत्र अमरकोशे क्लीबाव्ययन्तुपदिशं दिशोर्मध्ये विदिक्स्त्रियाम् इत्युक्तम्। अत्र शेखरकाराः नाव्ययीभाव अपञ्चम्याः इति अम एव विशेषणं न लुघभावस्य तु न व्यवच्छेदात् अपदिशम् इति यद्यपि नपुंसकहरस्वेनापि इदं सिद्ध्यति, तथापि चित्रगुरित्याद्यर्थम् आवश्यकेन गोस्त्रियोरित्यनेनापि इदं सिद्ध्यति इति तदुपन्यासः। दिश शब्दस्य शरदादिषु पाठेऽपि लिङ्गविशिष्टपरिभाषया अत्र न टच्
समासान्तप्रकरणे लिङ्गविशिष्टपरिभाषा अभावस्य ज्ञाप्सूत्रे भाष्ये उक्तत्वात् टाबन्तदिशादिशब्दः अकारान्तप्रकृत एवेति मते टचः प्राप्तेरेव अभावः अमरस्वारस्यात् दिश् शब्देन विग्रहेतु न ह्रस्वः प्रयोजनम्। शेखरकाराणाम् अयमाशयः। अत्र सूत्रे नावीभावादतोमुतपञ्चम्या इति सूत्रे अपञ्चम्या इति पदं तत् अमः एव विशेषणं न तु लुगभावस्य। नाव्ययीभावादतोमुतपञ्चम्याः इति अत्र अनुवृत्तं यद् लुगिति पदं तस्य तु इदं विशेषणं न भवति अपञ्चम्याः इति। कुतः इत्युक्ते सूत्रं कथं वर्तते? नाव्ययीभावादतोमुत्तु अपञ्चम्याः अम्मुत्तु अपञ्चम्याः इति तुशब्देन व्यवच्छिन्नात्। यत्र कुत्रापि तुशब्दः श्रूयते चेत् पूर्वेण अन्वयः। अमरकोशकारेण आरम्भे उक्तं त्वन्ताथादिनपूर्वभाक् इति। नाम यत्र तुशब्दः अन्ते वर्तते तत्र पूर्वान्वयः नास्ति। अथ शब्दः यत्र आदौ श्रूयते वाक्ये तत्रापि पूर्वेण अन्वयः नास्ति इति। यथा त्वन्तं न पूर्वान्वयी। उदाहरणार्थं पुलो मजा शचीन्द्राणि नगरे त्वमरावती इति। अत्र पुलो मजा शची इंद्राणी नगरी अमरावती इत्येवं रीत्या एतेषां सर्वेषां पर्यायत्वं न भोः। पुलोमजा शचीन्द्राणि पर्यायत्वं नगरी तु नाम एतावत् पुलोमजा शची इन्द्राणि इत्येषः अत्र सम्बन्धो नास्ति। नगरी तु अमरावती इन्द्रस्य नगरी तु अमरावती नगरी तु इन्द्रस्य नगरी तु अतः तुशब्दः यत्र श्रूयते तत्र पूर्वेण अन्वयः इति। अत्र भाष्यं तुर्नियमार्थः तुः क्रियते स नियामको भविष्यति अमेव अपञ्चम्याः। अत्र अमेव अपञ्चम्याः इति नाम अवधारणे तुः अस्मिन् सूत्रे नावीभवत् सूत्रे तेन अमेव अपञ्चम्याः अलुक्तु पञ्चम्याः अपि नाम अपञ्चम्याः अमेव अलुक्तु पञ्चम्याः लुगपि इत्यर्थः। अत्र प्रश्नः अपदिशम् इत्यत्र अव्ययीभावसमासः कृतः ह्रस्वः कर्तव्यः। ह्रस्वः कथं क्रियते इत्युक्ते गोस्त्रीविसर्जनसूत्रे ह्रस्वः क्रियते किन्तु नपुंसकलिङ्गे अयं शब्दः वर्तते। यथा पूर्वमुक्तं क्लीबाव्ययं त्वपदिशं क्लीबे वर्तते तेन ह्रस्वो नपुंसके प्रातिपदिकसूत्रेणैव ह्रस्वः सिद्ध्यति किल। अतः गोस्त्रियोरिति सूत्रस्य इदम् उदाहरणं कथं भवति इति प्रश्नः। समाधानम् उच्यते भोः भवदुक्तं सत्यं चित्रगोः इत्यादौ ह्रस्वसिद्धये तदारब्धं। तदारब्धं नाम गोस्त्रियोरुपसर्जनस्य इति। तेनापि अपदिशम् इत्यत्र ह्रस्वः शक्यः तावदेव। अनेनैव सूत्रेण इति नास्ति ह्रस्वो नपुंसके प्रातिपदिकसूत्रेणापि कर्तुं शक्यः। अत्र प्रश्नः दिश् शब्दः शरदादिगणे वर्तते। उपशरदं शरदः समीपम् इत्यर्थ। यथा अव्ययीभावे शरत्प्रभृतिभ्यः इति सूत्रेण टच् प्रत्ययः विहितः शरदः समीपम् उपशरदं वस्तुतः उपशरद् हलन्तं तस्मात् अव्ययीभावे शरत्प्रभृतिभ्यः इति सूत्रेण समासान्तः टच् विहितः। तद्रीत्या अपदिश् इत्यस्मादपि तत्र टच् कुतो न इति चेत् समाधानम् उच्यते लिङ्गविशिष्टपरिभाषामाश्रित्य टच् प्राप्तः सत्यं नाम प्रातिपदिकग्रहणे लिङ्ग्विस्टिक् ग्रहणमिति परिभाषामाश्रित्य टच् प्राप्नोति किन्तु समासान्तकार्येषु स न प्रवर्तते। टच् समासान्तकार्यं तत्र न प्रवर्तते। अत्र भाष्यं प्रमाणं कथमिति चेत् समासान्तेषु च अतिप्रसङ्गो भवति। नाम प्रातिपदिकग्रहणे लिङ्ग्विस्टिक् ग्रहणे परिभाषायाः स्वीकारे बहूनि प्रयोजनानि तत्र उक्तानि किन्तु तत्परिभाषायाः अङ्गीकारे दोषाश्च क्रमेण प्रदर्शिताः। तेषु दोषेषु अयमपि एकः दोषः समासान्तेषु च अतिप्रसङ्गो भवति राजाः सखिभ्यश्च यथा इह भवति मद्रराजः कश्मीरराजः एवं
मद्रराज्ञी कश्मीरराज्ञी इत्यत्रापि स्यात् इत्याक्षेपः। समाधानमुक्तं यान्येतस्याः परिभाषायाः प्रयोजनानि तदर्थमेषा कर्तव्या प्रतिविधेयं दोषेषु। यत्र दोषः याति तत्र परिभाषा नाश्रीयते अनित्यत्वात्। तत् कैयटेन स्पष्टमुक्तं। शक्तिलाङ्गलाङ्कुश तोमर यष्टि घट घटीधनुषु ग्रहेरुपसङ्ख्यानम् इति वार्तिकम्। अत्र शक्ति इत्यादि उपपदानि यत्र भवन्ति तदुपपदपूर्वकात् ग्रहधातोः अच् प्रत्ययः विहितः। तत्र वार्तिकं पश्यन्तु। शक्ति लाङ्गल अंकुश तोमर यष्टि घट घटी। वस्तुतः घट इति शब्दः एव उच्चार्यते वार्तिके। तेन किं भवति? प्रातिपदिकग्रहणे लिङ्ग्विस्टिक्स् परिभाषामाश्रित्य घटी शब्दस्य ग्रहणं सिद्ध्यत्येव। एवं सिद्धे सति अस्मिन् वार्तिके घटी शब्दोच्चारणं व्यर्थं सत् अस्याः परिभाषायाः अनित्यत्वं ज्ञापयति। तेन अनिष्टविषये नाम यत्र परिभाषायाः आश्रयेण दोषः याति, यथा प्रकृते मद्रराज्ञी कश्मीरराज्ञी इत्यत्र प्रातिग्रहणे लिङ्ग्विस्टिक् परिभाषा आश्रयेण दोषः तत्र न उपतिष्ठते इत्यवृ अनित्यत्वात् न उपतिष्ठते इत्यर्थः सिद्ध्यति। एतावता एतत् सूत्रार्थः सम्पन्नः। नावीयभावतत्त्वपञ्चमे सूत्रार्थः सम्पन्नः। सम्प्रति तृतीया सप्तम्योर्बहुलम् इति सूत्रव्याख्यानम् आदौ लघुव्याख्यानं क्रियते। अष्टाध्याय्यां द्वितीयाध्यायस्य चतुर्थे पादे चतुरशीतितममिदं सूत्रं तृतीया सप्तम्योर्बहुलम् इति। तृतीया सप्तम्योः बहुलम् इति पदविभागः द्विपदं सूत्रमिदं। तृतीया च सप्तमी च तृतीया सप्तम्यौ त्रयोः तृतीया सप्तम्योः इति द्वन्द्वसमासः। नावीभावाद् अतोऽनुपञ्चम्याः इति सूत्रात् अतः इति पदम् अवीभावादिति पदम् अम् इति च पदम् अनुवर्तते। तथा च अदन्तात् अव्ययीभावात् परयोः तृतीया सप्तम्योः बहुलम् अम्भावः इत्यर्थः। यथा अपदिशम् अपदिशेन अपदिशम् अपदिशे। पूर्वम् अपदिशे इत्यत्र प्रक्रिया साधिता। ततः सुपि कृते सति नावीभावतत्त्वपञ्चम्या इति सूत्रेण किं कृतं? सुपः नलुकु किन्तु तत्र अम् आदेशः भवति सुपः स्थाने इति। किन्तु तृतीया विभक्तिः सप्तमी विभक्तिः च तत्र भवति। तत्र विकल्पेन अमादेशः। अमादेशे सति अपदिशम् तदभावे तृतीया विभक्तिः अपदिशेन ज्ञानेन इतिवत्। एवं सप्तम्यामपि अपदिशम् अपदिशे इति। बहुलग्रहणात् सुमद्रम् उन्मत्तगङ्गम् इत्यादौ सप्तम्याः नित्यम् अमादेशः इति। अत्र शेखरकारः इत्यादौ इति बहुलग्रहणात् नाम तृतीया सप्तम्योर्बहुलं बहुलग्रहणात् सुमद्रम् उन्मत्तगङ्गम् इत्यादौ सप्तम्याः नित्यम् अमादेशः। तत्र तु इतः पूर्वं यथा अपदिशम् अपदिशेन उक्तं तद्रीत्या सुमद्रम् अन्यद् न वक्तव्यं। तृतीया भक्तिं तत्र न भवति। वक्तुं शक्य सुमद्रेण इति न भवति। एवम् उन्मत्तगङ्गम् उन्मत्त इति तु नैव भवति। अत्र शेखरकारः इत्यादौ इति न कौमुदीस्थां पङ्क्तिमादाय सुमद्रम् उन्मत्तगङ्गम् इत्यादौ आदिना एकविंशति भारद्वाजं सप्तगङ्गम् इत्यादि संग्रहः। अत्र बहुलग्रहणात् नित्यमेव अमादेशः एकविंशति भारद्वाजं तावदेव भवति। तृतीया भक्तिः नास्ति। एवं सप्तगङ्गम् इत्यत्रापि तत्र तृतीया भक्तिः न श्रूयते। नित्यं तत्र अमादेशः। बहुलग्रहणात् सुमद्रम् उन्मत्तगङ्गम् इत्यादौ नित्यम् अम्भावः इति कौमुदी। आदिशब्देन एकविंशति भारद्वाजम् एकविंशतिः भरद्वाजाः वंश्याः अस्य। अत्र संख्यावंश्येन इति सूत्रेण अविभवसमासः। समुदाय सप्तम्याः नित्यम् अमादेशः। बहुलग्रहणात् नित्यमेव। एवं सप्तानां गङ्गानां समाहारः इत्यर्थे नदीभ्यश्च इति सूत्रेण समासे सति समाहारि चैमुष्यति इत्युक्तत्वात् तत्र सप्तगङ्गम् इति नित्यम् अमादेशः भवति इति बहुलग्रहणात् इत्यर्थः। सप्तगङ्गेति समुदायात् सप्तम्याः नित्यम् अमादेशः। अत्र भाष्यं रुद्धि नदी समास संख्याव्ययेभ्यो नित्यं सुमद्रं सुमगधं रुद्धि
अस्मिन् अर्थे नाम मद्राणां वृद्धिः वृद्धिः रुद्धिः समानार्थकत्वम् एवं मगधानां वृद्धिः सुमद्रं सुमगधं नित्यमत्र अमादेशः नाम तृतीयायां वा सप्तम्यां तथैव एवं वृद्धि नदी समास नाम नदी नदीवाचकानां समासः यत्र भवति उन्मत्तगङ्गं लोहितगङ्गम् इतः पूर्वमुक्तं नदीभ्यश्च इति सूत्रेण तत्र नित्यम् अमादेशः बहुलग्रहणात् एवं संख्यावयव एकविंशतिभारद्वाजम् इत्यत्र नित्यं समासः इति भाष्यकारेणापि स्पष्टमिदमुक्तं कथं वृद्धि नदी समास संख्याव्ययेभ्यो नित्यं किं नित्यं बहुलग्रहणात् अं नित्यं यथा सुमद्रं सुमदमिति वृद्धि इत्यस्य उदाहरणद्वयम् एवं नदी समास उदाहरणद्वयं भवति उन्मत्तगङ्गं लोहितगङ्गमिति संख्याव्ययस्य उदाहरणं भवति एकविंशतिभारद्वाजम् इत्येवम् अनया रीत्या अस्मिन् पाठे गोस्त्रियोर्विसर्जनस्य इति सूत्रे स्त्रीशब्दे स्वरितत्वेन चातुर्थ्यकप्रत्ययस्य इत्युक्ते स्त्रियामित्यधिकारे विहितस्य स्त्रीप्रत्ययस्य ग्रहणं भवति इति अंशः निरूपितः गोकुलं कुक्कुटमयूर्यौ इत्यादौ ह्रस्वापत्तिः वारिता ततः शास्त्रीयोपसर्जनस्यैव अत्र ग्रहणम् इति निरूपितम् अधिराजकुमारः इत्यत्र ह्रस्वः साधितः एतावता तत्सूत्रार्थः सम्पन्नः ततः नावीभावदतोऽनुपञ्चम्या इति द्वितीयं सूत्रं तदर्थविचार अवसरे अपदिशम् इत्यत्र समासान्तस्य टचः न प्रवृत्तिः कुतः इत्युक्ते लिङ्गविशिष्टपरिभाषायाः अनित्यत्वात् तत्र भाष्यप्रामाण्यं प्रदर्शितं तत्र नपुंसकहरस्व इव गोस्त्रियोरित्यनेनापि ह्रस्वः इति प्रतिपादितम् अतः उपदिशमित्यत्र उभयथापि ह्रस्वः कर्तुं शक्यते इति अन्ते तृतीया सप्तम्योर्वचनसूत्रार्थविचार अवसरे भाष्यग्रन्थपरिशीलनम् इत्येवमाद्याः अंशाः अत्र पाठे विस्तरेण विचारिताः इति शम्